भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापकः अस्मि। अधुना भवद्भ्यः सर्वेभ्यः संयोगान्तस्य लोपः इति सूत्रम् अधिकृत्य ततः परं यनः प्रतिषेधो वाच्यः इति वार्तिकं तस्य प्रत्याख्यानप्रकारम् अधिकृत्य च अस्मिन् पाठे वक्तुकामः अस्मि। सुधी उपास्यः इत्यस्मिन् लक्ष्ये अणुदित्सूत्रबलेन दीर्घ ईकारस्य स्थानसाम्यमादाय ईकारस्य तालव्यस्य वर्णस्य स्थाने यन्वर्णेषु अन्यतमः यकारः तालव्यः आदेशत्वेन प्रवर्तते। प्रवृत्ते सति शुद्ध्युपास्यः इति रूपं सम्पन्नम्। ततः परम् अनचि च इति सूत्रेण धकारस्य द्वित्वं प्रवृत्तं, तेन सुधधयु उपास्यः इति रूपं सिद्धं। तत्र पूर्वधकारस्य झलां झषि इति सूत्रेण धकारस्य दकारे सुदधयुपास्यः इति रूपं सम्पद्यते। एवं सिद्धे सति तस्मिन् संदर्भे सूत्रेण अनेन आक्षेपः उद्भावितः संयोगान्तस्य लोपः इत्यस्य। आदौ अस्य सूत्रस्य अर्थं पश्यामः। संयोगान्तस्य लोपः इति हि सूत्रम्। संयोगान्तस्य लोपः इत्यत्र पदद्वयं वर्तते। संयोगान्तस्य लोपः इति पदस्य इत्यस्मिन् अधिकारे वर्तते इदं सूत्रम्। संयोगान्तस्य इत्येतत् पदस्य इत्यस्य विशेषणम्। एवञ्च संयोगान्तस्य पदस्य लोपः भवति इति अस्य सूत्रस्य अर्थः सिद्ध्यति। सुधी उपास्यः इति स्थिते यनादेशे शुद्ध्युपास्यः इति जाते अणचिचति सूत्रेण द्वित्वे धकारस्य सुधुधु उपास्यः इति जाते तत्र धकारस्य जलां झषझषीत् सूत्रेण धकारस्य दकारे सुधुधु उपास्यः इति जाते संयोगान्तस्य लोपः इति सूत्रेण अनेन अत्र यकारस्य लोपः आपाद्यते। को नाम संयोगः इति चेत् उच्यते हलोऽनन्तरा संयोगः इति सूत्रं पाणिनिना रचितं वर्तते। अनेन सूत्रेण संयोगसंज्ञा विधीयते। केषाम् अज्भिः अव्यवहितानां हलां संयोगसंज्ञा विधीयते। एवञ्च संयोगान्तस्य लोपः इति सूत्रेण संयोगान्तस्य पदस्य लोपविधानात् अलोन्त्य परिभाषया अन्त्यस्य स च लोपः भवति। यस्य पदस्य अन्ते संयोगवर्णः अस्ति, संयोगसम्यकः वर्णः वर्तते, तादृशं यत् संयोगान्तं पदं तस्य लोपः भवति। अलोन्त्य परिभाषया अन्त्यस्य स च लोपः भवति। अतएव सिद्धान्तकौमुद्यां गदितं संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इति। एवञ्च अन्तर्वर्ति सुपा सुधुधु इत्यस्य पदत्वं सम्पाद्य अनेन सूत्रेण यकारस्य लोपः प्राप्तः। लोपे कृते अनिष्टं सिद्ध्यति। अतः लोपवारणाय वार्तिककृता वार्तिकम् आरब्धं यनः प्रतिषेधो वाच्यः इति। संयोगान्तस्य यनः लोपो न वक्तव्यः इति तस्य वार्तिकस्य अर्थः। एवञ्च अनेन वार्तिकेन सुधुधु उपास्यः इत्यत्र यकारस्य परित्राणं भवति, यकारस्य लोपः वार्यते। एवमेव मध्वरिः धात्रंशः इत्यादौ च वार्तिकेन अनेन लोपः परिह्रियते। परन्तु भाष्यकृता वार्तिकमिदं प्रत्याख्यातं दृश्यते। एवं सति मनसि सद्यः विचिकित्सा उदेति यदि वार्तिकमिदं प्रत्याख्यातं तर्हि यनः संयोगान्तस्य लोपः कथं वार्यते इति। यत्र यत्र भाष्यकारः किञ्चित् वचनं प्रत्याचष्टे तत्र तत्र तद्वचनफलं
प्रकारान्तरेण संसाध्य तद्वचनं प्रत्याचष्टे इति वयं द्रष्टुं शक्नुमः। एवमेव अत्रापि यनः प्रतिषेधो वाच्यः इति वार्तिकस्य फलम् अन्यथा रीत्या सिद्ध्यति इति तद्वार्तिकं प्रत्याख्यातं वर्तते भाष्यकारेण। तत् कथं प्रत्याख्यातमिदं वार्तिकम् इति चेदुच्यते संयोगान्तस्य लोपः इति सूत्रे झलोझली इत्यस्मात् सूत्रात् झलः इति पदम् अपकृष्यते। झलोझली इत्यस्मिन् सूत्रे झलः इति इदं पदं पञ्चम्यन्तं पदम्। पञ्चम्यन्तं पदं ततः अत्र अपकृष्टं प्रकृतसूत्रे षष्ट्यन्ततया परिणमते च। एवञ्च संयोगान्तस्य लोपः इत्यस्य संयोगान्तस्य झलः लोपो भवति इति तदर्थः। यन्वर्णानां जल प्रत्याहारानन्तर्भूतत्वात् लोपस्य प्राप्तिरेव न इति तद्वार्तिकं प्रत्याख्यातं भाष्यकृता। एवञ्च संयोगान्तस्य झलः लोपो विधीयते संयोगान्तस्य लोपः इति सूत्रेण। अतः न कश्चन यन् प्रत्याहारः झल प्रत्याहारे अंतर्भूतः। झल प्रत्याहार बहिर्भूतः प्रत्याहारः अयं यन् प्रत्याहारः। अतः झलः इति पदम् अपकृष्य वार्तिकमिदं प्रत्याख्यातं वर्तते भाष्यकृता। झलोझली इति सूत्रात् यद् झलः इति पदम् अपकृष्टं तद् वाक्यभेदेन सम्बध्यते। प्रथमं वाक्यं भवति संयोगान्तस्य लोपः भवति इति। द्वितीयं वाक्यं भवति संयोगान्तस्य झलः लोपो भवति इति। प्रथमेन वाक्येनैव संयोगान्तस्य झलः अझलः च लोपे सिद्धे आरभ्यमानेन द्वितीयवाक्येन प्रथमवाक्यस्य क्वाचित्कत्वम् अनुमीयते। किमर्थम् एवं वाक्यद्वयं कल्पनीयम् इति चेत् अस्य फलं दृश्यते। युष्मत् शब्दात् सुप्रत्यये परे तत्र ङे प्रथमयोरम् इति सूत्रेण अमादेशो विधीयते। एवमेव युष्मत् शब्दात् जस् प्रत्यये परेपि अमादेशः विधीयते। प्रथमा द्वितीया विभक्त्योः युष्मदस्मत् शब्दाभ्यां परत्र विद्यमानयोः प्रथमा द्वितीया विभक्त्योः ङे प्रत्ययस्य अमादेशो विधीयते ङे प्रथमयोरम् इति सूत्रेण। तथा युष्मत् शब्दात् जस् प्रत्यये कृते जस् प्रत्ययस्य स्थाने ङे प्रथमयोरम् इति सूत्रेण अमादेशे अमादेशोत्तरं यूयवयौ जसि इति सूत्रेण यूयादेशे अथवा वयादेशे इदानीम् अदन्तात् सर्वनाम्नः परत्र अमादेशो विधिः वर्तते। तस्मिन् अमादेशे जस्त्वम् अतिदिश्य शीभावः आशङ्कितः। तत्र शीभाववारणाय अम् इत्यस्मिन् आदेशे मकारान्तरमेकं प्रश्लिष्य मान्त एव अयम् अमादेशो भवति इत्यर्थः उक्तः। तर्हि मकारः तत्र प्रश्लिष्टश्चेत् तर्हि तस्य मकारस्य श्रवणं कुतो न इति प्रश्ने तत्र संयोगान्तस्य लोपः इति सूत्रेण तत्र मकारस्य लोपः विहितः इत्युक्तम्। यदि अत्र झलः इति पदम् अपकृष्टं स्यात् वाक्यभेदश्च न कल्पितः स्यात् तर्हि अत्र मकारस्य लोपोपि न स्यादिति एतादृशफलसिद्धिः अत्र न स्यात्। अत्रापि अमादेशस्य जस्त्वम् अतिदिश्य शीभावः स्यात्। तर्हि अत्र शीभाववारणाय मकारमेकं प्रश्लिष्य मकारस्य लोपः कल्पितः। अतः एतादृशं फलम् अत्र जलः इति पदम् अपकृष्य वाक्यभेदं परिकल्प्य एकेन वाक्येन संयोगान्तस्य लोपः विधीयते अपरेण वाक्येन संयोगान्तस्य झलः लोपः विधीयते। तर्हि प्रथमवाक्येन झलः अझलः च लोपे सिद्धे द्वितीयवाक्यं किमर्थमिति चेत् तद्वितीयवाक्यं पूर्ववाक्यस्य क्वाचित्कत्वं ज्ञापयति। अतः सर्वत्र संयोगान्तस्य लोपः इति प्रथमवाक्येन सर्वत्र संयोगान्तस्य लोपः न भवति सति गमके एव प्रवर्तते। द्वितीयवाक्येन संयोगान्तस्य झलः लोपः विधीयते। एवं च प्रथमवाक्यस्य क्वाचित्कत्वात् तेन वाक्येन सुधु इ उपास्यः इत्यत्र लोपस्य प्रवृत्तिर्न तस्य वाक्यस्य अप्रवृत्तिस्थलं भवति इदम्। तेन ङे प्रथमयोरम् इत्यत्र अमादेशस्य स्यादेशे निवृत्त्यर्थं मकारान्तर प्रश्लेषे तत्र मकारस्य लोपः अझल्त्वेपि प्रथमवाक्येन सेत्स्यति। संयोगान्तस्य लोपः इत्यत्र अन्तग्रहण प्रयोजनम् अधिकृत्य अधुना पश्यामः। पदस्य इत्यधिकारस्य सत्वात् संयोगस्य लोपः इति सूत्रप्रणयनेनैव
संयोगान्तस्य लोपः इत्यर्थः सिद्ध्यति। पदस्य इत्यस्य विशेषणत्वेन संयोगस्य इत्यस्य अन्वयात् तदन्तविधिनैव संयोगान्तस्य पदस्य लोपो भवति इत्यर्थः सिद्धः। एवं सति किमर्थं सूत्रे अनपेक्षितम् अन्तग्रहणम् इति शङ्का मनसि उदेति। हलोऽनन्तरा संयोगः इति सूत्रेण अज्भिः अव्यवहितानां हलां संयोगसंज्ञा विधीयते। तस्मिन् सूत्रे कश्चन आक्षेपः कृतः। प्रवर्तमाना इयं संयोगसंज्ञा प्रत्येकं हल् वर्णस्य प्रसज्यते उत हल् समुदायस्य इति। तत्र प्रत्येकं हल् वर्णस्य संयोगसंज्ञा भवति इति पक्षे दोषा बहवः अभिहिताः भाष्यकारेण। तत्र अन्यतमोऽयं दोषः दृशत् करोति इत्यत्र प्रत्येकं हल् वर्णस्य संयोगसंज्ञा पक्षे तकारककारयोः उभयोरपि संयोगसंज्ञायाः सत्वात् दृशत् इति पदं संयोगान्तं पदम् एवं च तस्य पदस्य संयोगान्तत्वात् तत्र संयोगान्तस्य लोपः इति सूत्रेण तकारस्य लोपः स्यादिति दोषः आगतः। एवं सति तत्र तकारलोपपरित्राणाय संयोगान्तस्य लोपः इति सूत्रे अन्तग्रहणसामर्थ्यात् संयोगौ अन्तौ यस्य तस्य संयोगान्तम् इति द्विवचनान्तेन समासम् आसाद्य दृशत् इत्यत्र द्वयोः संयोगसंज्ञकयोः हल् वर्णयोः तत्र पदान्ते असत्वात् तकारस्य लोपः वारितः। वृत्तौ हि उपसर्जनानाम् एकत्वसंख्या औत्सर्गिकी द्वित्वादिकं तु प्रयत्नलभ्यम् इति संयोगसंज्ञा सूत्रे भाष्ये स्थितम्। एवम् अत्र अन्तग्रहणोपादान प्रयत्नाधिक्यात् संयोगौ अन्तौ यस्य इति द्विवचनान्तेन समाससिद्ध्या दृशत् इत्यत्र तकारलोपः वार्यते। इदमेव अन्तग्रहणस्य प्रयोजनम्। परन्तु अत्रापि शब्दरत्नकृत् विप्रतिपद्यते दीक्षिताशयात्। हलोऽनन्तरा संयोगः इति सूत्रे भाष्ये प्रत्येकं हल् वर्णस्य संयोगसंज्ञा इति पक्षः दूषितः। समुदायस्यैव संयोगसंज्ञा इति सिद्धान्तितत्वात् प्रत्येकं हल् वर्णस्य संयोगसंज्ञा पक्षे प्रसक्तस्य दोषस्य वारणाय यः प्रयासः अन्तग्रहणोपादानरूपः सः विफल एव। एवं च सूत्रे अस्मिन् अन्तग्रहणं व्यर्थमेव इति शब्दरत्नकृतः आशयः। अत्र कैश्चिदुक्तं च खण्डयति शब्दरत्नकृत्। तद्धि संयोगान्तस्य लोपः इत्यत्र त्रीणि पदानि वर्तन्ते। संयोग अन्तस्य लोपः इति पदस्य इत्यधिक्रियते। संयोग इत्येतद् लुप्तषष्ठीकं पदं पदस्य इत्येतद् अन्तविशेषणस्य पदस्य इत्येतद् अन्तविशेषणस्य संयोग इत्येतदपि पदस्य इत्येतद् अन्तस्य इत्यस्य विशेषणं संयोग इत्येतदपि। तेन संयोगान्तस्य सतः पदान्तस्य लोपो भवति इत्यर्थः सिद्धः। एतादृशार्थलाभाय अन्तग्रहणमिति कैश्चिदुक्तं तद् असत्। संयोगान्तं पदान्तरूपं लक्ष्यमेव न प्रसिद्धम्। अतः एतादृशार्थकथनस्यापि प्रयोजनाभावात् तदयुक्तमिति शब्दरत्नकृत अभिप्रैति। यनः प्रतिषेधो वाच्यः इति वार्तिकेन सुधु इ उपास्यः इत्यत्र यकारलोपः वारितः। झलो झलि इति सूत्रात् झल्ग्रहणापकर्षेण च संयोगान्तस्य झलः लोपविधानेन यकारस्य अथवा यन्वर्णानां झलि अनन्तर्भावात् यन्वर्णानां लोपप्रसक्तेरेव अभावेन यनः प्रतिषेधो वाच्यः इति इदं वचनं प्रत्याख्यातम्। अयम् एकः प्रकारः तद्वार्तिकप्रत्याख्याने। अन्यया च रीत्या तद्वार्तिकं प्रत्याख्यातं दृश्यते भाष्यकृता। तद्धि असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषामादाय वार्तिकमिदं प्रत्याख्यातं। तत् कथमिति पश्यामः। सुधि उपास्यः इत्यत्र इको यनचि इति सूत्रेण यनादेशे सुध्युपास्य इति रूपं जायते। इदं शास्त्रं बहिरङ्गं भवति। पदद्वयसम्बन्धि वर्णद्वयापेक्षत्वात् अथवा परत्र विद्यमान अज्वर्ण निमित्तकत्वात् यनादेश विधायकं शास्त्रं बहिरङ्गम् इति आयाति। संयोगान्तस्य पदस्य अन्त्यस्य संयोगस्य लोपः विधीयते संयोगान्तस्य लोपः इति सूत्रेण। नेदं पदद्वय संबंधि वर्णद्वयापेक्षं कार्यं नापि परनिमित्तकञ्च। अतः इदं शास्त्रम् अन्तरङ्गं भवति। तथा च अन्तरङ्गे कर्तव्ये जातस्य बहिरङ्गस्य असिद्धत्वबोधनात् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गे लोपे कर्तव्ये बहिरङ्गस्य यनः अत्र असिद्धत्वात् लोपविधायकशास्त्रदृष्ट्या
तत्र यन एव असिद्धत्वात् असत्वात् वा लोपस्य प्रसक्तिरेव न इति तत्र लोपवारणाय आरब्धमिदं वचनं यन प्रतिषेधो वाच्यः इति तदनावश्यकम् इत्यभिप्रायेण तद्वार्तिकं प्रत्याख्यातम्। अयं तद्वार्तिक प्रत्याख्याने द्वितीयः प्रकारः। अत्र कश्चन आक्षेपः समुदेति। वाह ऊठ इति सूत्रेण ज्ञापिता इयं परिभाषा, तच्च सूत्रं षष्ठाध्याये वर्तते। वाह ऊठ इति षष्ठाध्यायस्थ सूत्रेण ज्ञापितया असिद्धं बहिरंगमन्तरंगे इति परिभाषया वार्तिकं तत् प्रत्याख्यातम्। तन्नयुक्तं षष्ठाध्यायीस्था इयं परिभाषा त्रिपादीस्तं लोपविधायकं शास्त्रम् अन्तरंगं नैव पश्यति। सपादसप्ताध्यायीं प्रति त्रिपाद्याः पूर्वत्रासिद्धमिति सूत्रेण असिद्धत्वबोधनात् असिद्धं बहिरंगमन्तरंगे इति षाष्ठ परिभाषा दृष्ट्या अंतरंगशास्त्रस्यैव असिद्धत्वात् अंतरंगशास्त्र दृष्ट्या अंतरंगे कर्तव्ये बहिरंगमसिद्धम् इत्यर्थबोधस्यापि असंभवः। तत्परिभाषायाः अत्र संचार एव असंभवः, येन यनः लोपवारणं स्यात्। अतः तां परिभाषामादाय वार्तिकप्रत्याख्यानं न संगच्छते इति चेत् न। कार्यकालपक्षे तत्परिभाषायाश्च विधिदेशीयत्वात् न तत्परिभाषया लोपवारणे किंचित् बाधकम्। अतः तया परिभाषया लोपवारणस्य संभवात् वार्तिकं प्रत्याख्यातुं शक्यमेव इति समाधानमुक्तम्। तदुपरि पुनः आक्षेपः कृतः। यनादेश विधायकशास्त्रस्य बहिरंगत्वं प्रतिपादितं तन्न संभवति इति। तत्र काचित् परिभाषा वर्तते, नाजानन्तरे बहिष्टप्रक्लृप्तिः इति। नाजानन्तरे बहिष्टप्रक्लृप्तिः इति परिभाषया यनादेश विधायकशास्त्रस्य बहिरंगत्वमेव वार्यते। अव्यवहितम् अचं निमित्तीकृत्य प्रवर्तमानस्य कार्यस्य बहिरंगभूतस्य बहिरंगत्वं नास्ति इति प्रतिपादयति सा परिभाषा। प्रवर्तमाने अंतरंगे कार्ये कर्तव्ये अजानन्तर्य बहिष्टप्रक्लृप्तिः न इति अन्वयः द्रष्टव्यः। अत्र आपाततः परिभाषार्थम् अजानन् हि पूर्वपक्षी बहिरंगस्य बहिरंगत्व निषेधम् आपादयति। अस्य समाधानमुच्यते। नाजानन्तरे बहिष्टप्रक्लृप्तिः इति परिभाषा अनित्या, सा न सार्वत्रिकी। केन इति सूत्रनिर्देश एव अस्याः अनित्यत्वज्ञापकम्। क इ अणः इति स्थिते लक्ष्यगतपरत्वमादाय इकारस्य अनादेशः प्राप्तः। क इ अत्र अकारस्य इकारस्य च गुणः प्राप्तः। यनादेशः बहिरंगः पदान्तरघटितवर्णनिमित्तकत्वात्, गुणः अन्तरंगः एकस्मिन्नेव पदे निमित्तनिमित्तिनो सद्भावात्। अतः असिद्धं बहिरंगमन्तरंगेदि परिभाषया यनादेशस्य बहिरंगत्वेन असिद्धत्वात् आदौ गुणे पूर्वरूपे च कृते केणः इति निर्देशः जायते। यदि नाजानन्तर्य परिभाषा नित्या स्यात् तर्हि अनया परिभाषया इव यनादेशस्य बहिरंगत्व निषेधेन आदौ यनादेश प्रवृत्त्या केणः इति निर्देश एव असंगतः स्यात्। परन्तु तादृशस्य निर्देशस्य सत्वात् तस्याः परिभाषायाः अनित्यत्वं ज्ञाप्यते अनेन निर्देशेन। अतः अस्याः परिभाषायाः अनित्यत्वात् अनया परिभाषया यनः बहिरंगत्वस्य निषेधः न संभवति। अतः असिद्धं बहिरंगमन्तरंगे इति परिभाषया यनः बहिरंगत्वेन असिद्धत्वात् लोपं प्रति न लोपस्य प्रसक्तिः। अतः तया परिभाषया एव यनः लोपवारण संभवे वार्तिकं तदनावश्यकमेव। किंच नाजानन्तर्य परिभाषायाः नात्र प्रवृत्तिः। अव्यवहितम् अचं निमित्तीकृत्य प्रवर्तमाने अंतरंगे कार्ये कर्तव्ये एव बहिरंगस्य बहिरंगत्वं निषिध्यते तया परिभाषया। अत्र अंतरंगस्य लोपस्य अजानन्तर्यत्वाभावात् तस्मिन् कर्तव्ये बहिरंगस्य बहिरंगत्व निषेधः दुर्लभ एव। अतः नाजानन्तर्य परिभाषायाः अत्र स्थले संचार एव भवितुं नार्हति। बहिरंग परिभाषायाः प्रवृत्त्या तत्र यनः लोपः वार्यते इति तद्वार्तिकस्य प्रत्याख्यानं संगच्छते एव। वस्तुतस्तु नाजानन्तर्य बहिष्टप्रक्लृप्तिः इति परिभाषा तु ओमाङ्गौश्च इति सूत्रे आङ्ग्रहणाद् अनित्या। कथमिति चेत् उच्यते शिव आ इहि इत्यत्र सवर्णदीर्घः प्राप्तः गुणश्च प्राप्तः। धातूपसर्गकार्यत्वात् गुणस्य अन्तरंगत्वात् आदौ गुणस्य प्रवृत्तिः।
शिव एहि इति जाते वृद्धिः अत्र प्राप्नोति ओमांगोश्च इति पररूपं च प्राप्नोति। ओमि आङि च आत् परे पररूपम् एकादेश स्यात् इत्यर्थकत्वात् ओमांगोश्च इति सूत्रस्य विशेषविहितत्वात् वृद्धिं बाधित्वा पररूपे शिवेहि इति रूपम्। इदं रूपं तु आदौ सवर्णदीर्घस्य ततः परं गुणस्य च प्रवृत्त्या एव सिद्ध्यति, परन्तु सवर्णदीर्घस्य बहिरङ्गत्वेन बाधात् आदौ गुणः प्रवर्तते, ततः परं वृद्धिविधानार्थं वृद्धिं बाधित्वा पररूपविधानार्थम् आङ्ग्रहणम्। यदि नाजानन्तर्य परिभाषा नित्या स्यात् तर्हि सवर्णदीर्घस्य बहिरङ्गस्य बहिरङ्गत्वनिषेधात् तया परिभाषया सवर्णदीर्घस्य बहिरङ्गत्वनिषेधेन आदौ सवर्णदीर्घस्य प्रवृत्त्या ततः परं गुणस्य च प्रवृत्त्या एव शिवेहि इति रूपसिद्ध्या वृद्धिबाधनाय कृतम् आङ्ग्रहणं व्यर्थम्। तद्व्यर्थं सत् तस्याः अनित्यत्वज्ञापनद्वारा तस्य सवर्णदीर्घस्य बहिरङ्गत्वस्य निषेधाभावात् तस्य सवर्णदीर्घस्य बहिरङ्गत्वेन असिद्धत्वात् आदौ गुणस्य प्रवृत्तिर्भवति। आदौ गुणस्य प्रवृत्त्या शिव एहि इति जाते तदानीं प्रवर्तमानायाः वृद्धेः बाधनाय आङ्ग्रहणं सार्थकं दृश्यते। अतः ओमांगोश्च इति सूत्रस्थम् आङ्ग्रहणमेव अस्याः परिभाषायाः अनित्यत्वे ज्ञापकं, न केरणः इति निर्देशः। पदसंस्कारपक्षे तन्निर्देशस्य सूपपन्नत्वात् केणः इत्ययं निर्देशः पदसंस्कारपक्षे सूपपन्नः भवति। किञ्च अष्टाध्यायी पाठगतपरत्वाश्रयणे च आदौ गुणस्यैव प्रवृत्तिर्भवति, एवं च सस निर्देशः सूपपन्न एव। तदेतदुक्तं प्रौढमनोरमायां यन इति वाचनिकं यद्वा वाच्यः व्याख्येयः, यनः प्रतिषेधो वाच्यः इति इदं वचनं वाचनिकं, वाच्यः इत्यस्य व्याख्येयः इति वा अर्थः कर्तव्यः। व्याख्या च द्वेधा, झलोझली इत्यतः झल्ग्रहणम् अपकृष्य झल एव लोपो विधीयते इति, अंतरंगे लोपे कर्तव्ये बहिरंगस्य न असिद्धत्वम् इति वा। एवं च द्वाभ्यां प्रकाराभ्याम् असिद्धं झलोझली इति जलः इत्यपकर्षणात् असिद्धं बहिरंगमन्तरंगे इति परिभाषायाः आश्रयणाच्च तद्वार्तिकं प्रत्याख्यातम् इति तात्पर्यम्। न च शाष्टी असिद्ध परिभाषा त्रिपादीस्तत्वेन असिद्धं अंतरंगं लोपं न पश्यति इति वाच्यं कार्यकालपक्षाभ्युपगमात्। न च नाजानन्तर्ये बहिष्ठ प्रक्लृप्तिः इति निषेधः तस्याः अनित्यत्वात्। उत्तरकाल प्रवृत्ते लोपे अजानन्तर्या भावाच्च। एवं च यदन्तरंगं कार्यं वर्तते लोपः तस्य अजानन्तर्य नास्ति इति कारणात् तस्य बहिरंगत्व निषेधोपि न संभवति। तथा च वार्तिकं संयोगान्तस्य लोपे यनः प्रतिषेधः न वा झलो लोपात् बहिरंगलक्षणद्वाद्वा इति। इह यतोद्देशपक्षे आद्यं वार्तिकद्वयं तृतीयं तु कार्यकालपक्षे इति विवेकः। अर्थात् संयोगान्तस्य लोपः यनः प्रतिषेधः इति वार्तिकं वा जलग्रहणम् अपकृष्य तद्वार्तिक प्रत्याख्यान प्रकारश्च यतोद्देशपक्षे इति बोध्यं। बहिरंग परिभाषया यनः लोपादेशवारणं तु कार्यकालपक्षरीत्या इति बोध्यं। ततः परं कश्चन विचारः आरब्धः। अत्र कश्चन विचारः प्रस्तूयते। अत्र केषाञ्चन उक्तिं खण्डयति अत्र दीक्षितः। आदौ तस्ते यत्तुकाराणां मतम् अत्र अनूद्यते। काव्यम् आचक्षाणः, कलत्रम् आचक्षाणः, शाल्वम् आचक्षाणः इत्यर्थे काव्य कलत्र शाल्व शब्देभ्यः कृताचष्टार्थक निजन्तेभ्यः कर्तरि विच प्रत्यये कृते अथवा क्विप् प्रत्यये कृते निचः इष्टवद्भावेन टेः लोपे विचं निमित्तीकृत्य नेः लोपे विचश्च लोपे काव्यु कलत्र शाल्व इत्येवं सिद्धे कृदन्तत्वात् एतेषां प्रातिपदिक संज्ञायाम् एभ्यः प्रातिपदिकेभ्यः सुप्रत्यये हल्याभ्यो दीर्घात् सुतिः सपृक्तं हल् इति सूत्रेण सुलोपे संयोगान्तस्य लोपः इति सूत्रेण काव्यु इत्यत्र यकारलोपे काव् इति रूपम्, कलत्र इत्यत्र रेपलोपे कलत् इति रूपम्, शाल्व इत्यत्र वकारलोपे शाल् इति रूपम् इति
एवं रीत्या रूपाणि सिद्ध्यन्ति इति केचन आहुः। एवमेव अदभ्रयते अदभ्रमाचक्षाणः इत्यर्थे अदभ इति च रूपं सिद्ध्यति इति केषाञ्चन अभिप्रायः। तद् न समीचीनम्, एतादृशानां रूपाणां सिद्धिः भवितुं नार्हति इति केषाञ्चन मतमत्र खण्डयति। पूर्वोक्तस्थलेषु संयोगान्तस्य लोपस्य सम्भव एव नास्ति। काव्य कलत्र शाल्व इत्यादिषु स्थलेषु संयोगान्तस्य लोपः इति सूत्रेण यकारस्य रेफस्य वकारस्य च लोपस्य प्रसक्तिरेव न। यतः पूर्वोपस्थितिकम् अन्तरङ्गं परोपस्थितिकं बहिरङ्गम् इति अपरोपि कश्चन अन्तरङ्ग बहिरङ्ग भावः वर्तते। एतादृश अन्तरङ्ग बहिरङ्ग भावस्य सत्वात् परोपस्थितानाम् अकार लोप निलोप क्विलोपानां विज्लोपस्य च बहिरङ्गत्वं पूर्वोपस्थितिकत्वात् यकारलोपः अन्तरङ्गः, अतोलोपः इति सूत्रविहित अकारलोपः, नेरनिटि इति सूत्रविहित निलोपः, क्विलोपः अथवा विज्लोपः, एते सर्वे बहिरङ्गभूता भवन्ति। अतः परोपस्थितानाम् अकारलोप निलोप क्विलोप विलोपानां बहिरङ्गत्वेन असिद्धत्वात् संयोगान्तस्य पदस्यैव अत्र अभावात् न तेन सूत्रेण यकार रेफ वकाराणां लोपः संभवति। यदि पूर्वोक्तान्तरङ्ग बहिरङ्ग भावस्य अप्रसिद्धत्वं यदि उच्येत तर्हि पूर्वोक्तानां रूपाणां सिद्धिस्तु न भवति तदानीमपि। एतेभ्यः शब्देभ्यः कृतनिजन्तेभ्यः यदि क्विप्रत्ययो भवति तर्हि काव्यशब्दे यलोपोत्तरं वकारस्य ऊठाभाव्यं छोषूडनुनासिके च इति सूत्रेण तदानीमपि काव् इति रूपस्य प्रसक्तिर्न। एवमेव शाल्व शब्दे च वकारस्य ऊठ् स्यात्, तत्रापि शाल् इति रूपस्य संभावना नास्ति। यलोपस्य अकारलोपस्य वा स्थानिबद्भावेन तत्र सत्वमापाद्य उभयत्र ऊठः प्रसक्तिर्नास्ति इति यदि आपत्तिः दीयेत तदपि न। क्वौलुप्तं न स्थानिवद् इत्यनेन स्थानिबद्भाव निषेधः तत्र भवति। क्विप्रत्ययं निमित्तीकृत्य यद् लुप्तं तस्य स्थानिबद्भावो न भवति इति तस्य वार्तिकस्य अर्थः। च क्वौलुप्तं न स्थानिवद् इत्यनेन स्थानिबद्भाव निषेधेन यलोपस्य अकारलोपस्य च स्थानिबद्भावेन सत्वमादाय ऊठः वारणं नैव संभवति। अतः क्विप्रत्यये तु अवश्यम् ऊठाभाव्यम्, एवं सति काव् शाल इत्येवं रूपाणि नैव सिद्ध्येयुः। विचिकृते तु लोपो व्योर्वलि इति सूत्रेण वकारस्य लोपः भवति। आहत्य क्विपि वा विचि वा कृते पूर्वोक्तरूपाणां सिद्धिस्तु नैव भवति। अतः पूर्वोक्तानां रूपाणाम् अनभिधानमेव बोध्यम्। यदि एतादृशानि लक्ष्यानि स्युः तर्हि यणः प्रतिषेधो वाच्यः इति वार्तिकेन अत्र पूर्वोक्तेषु स्थलेषु यकाररेफ वकाराणां लोपनिषेधे प्राप्ते अनिष्टापत्तिः स्यात्। एतादृशानां लक्ष्याणां साधनाय वार्तिकस्य प्रतिप्रसवरूपवचनस्यैव वक्तव्यम् उचितं, न तु तद्वार्तिकस्य प्रत्याख्यानम्। अतः एतत् सन्दर्भस्थ भाष्यपर्यालोचनेन वयम् अमुं विषयं ज्ञातुं शक्नुमः यत् एतादृशानां लक्ष्याणाम् अनभिधानकथनमेव उचितम् इति। अतः एतादृशानि रूपाणि नैव सन्ति।